नमो नमः। अहं दयाकर दाब्के, पुणेनगरे वसामि। मम वयः अस्ति 370 73। अहं स्टेट् बैङ्क् आफ् इण्डियातः निवृत्तः अभवम्। तत्पूर्वमेव अहं संस्कृतभारत्यां सम्भाषणम् अपठं, संवादशालायाम् अपि भागं गृहीतवान्। तदनन्तरं मया बहूनां हिन्दीमराठीगीतानां यथामति संस्कृतरूपान्तरं कृतमस्ति। अद्य आगस्ट् मासस्य 13 दिनाङ्के महाराष्ट्रे श्रावणमासस्य आरम्भः अभवत्। तन्निमित्तम् एकं सुप्रसिद्धं हिन्दीचित्रपटगीतं श्रावणमाससम्बद्धम् अस्ति। तस्य रूपान्तरं श्रावयामि। तत् कृपया श्रूयताम्, अभिप्रायश्च दीयताम् इति प्रार्थये। गर्जन् वर्षन् श्रावण आगच्छत्, गर्जन् वर्षन् श्रावण आगच्छत्, नानयत् साकं मदीयं वियुक्तं दहितं, नानयत् साकं मदीयं वियुक्तं दहितं, सखि किं करिष्ये। गर्जन् वर्षन् श्रावण आगच्छत्। रिमझिम मेघा वर्षन्ति, मन्दं मन्दं मेघा वर्षन्ति, क्षोभते मानसं मीनैव, क्षोभते मानसं मीनैव, जातं निष्प्रभं रक्तं दुःकुलं, प्रियो नैवागच्छत्, जातं निष्प्रभं रक्तं दुःकुलं, प्रियो नैवागच्छत्। गर्जन् वर्षन् श्रावण आगच्छत्, गर्जन् वर्षन् श्रावण आगच्छत्, सततं सवेगं वातो वाति, विद्यति कायं बाण इव, सततं सवेगं वातो वाति, विद्यति कायं बाण इव, सखि विद्यति कायं बाण इव, निमिषार्धे मे क्लिद्यते दुःकुलं, दहति हृदयं, निमिषार्धे मे क्लिद्यते दुःकुलं, दहति हृदयं, किं करिष्ये। गर्जन् वर्षन् श्रावण आगच्छत्, गर्जन् वर्षन् श्रावण आगच्छत्, नानयत् साकं मदीयं वियुक्तं दहितं, नानयत् साकं मदीयं वियुक्तं दहितं, सखि किं करिष्ये। गर्जन् वर्षन् श्रावण आगच्छत्। धन्यवादः। नमो नमः। सूचनाः अपि दीयन्ताम्। धन्यवादः। पुनर्मिलामः।